श्रीहरये नमः। दशका 96 भगवद्विभूति ज्ञान कर्म भक्ति योगम्। त्वं हि ब्रह्मैव साक्षात् परमुरुमहिमन् अक्षराणाम् अकारः तारो मन्त्रेषु राज्ञां मनुरसि मुनिषु त्वं भृगुर्नारदोऽपि प्रह्लादो दानवानां पशुषु च सुरभिः पक्षिणां वैनतेयः नागानामस्यनन्तः सुरसरिदपि च स्रोतसां विश्वमूर्ते ब्रह्मण्यानां बलिस्त्वं क्रतुषु च जपयज्ञोऽसि वीरेषु पार्थः भक्तानामुद्धवस्त्वं बलमसि बलिनां धाम तेजस्विनां त्वं नास्त्यन्तस्त्वद्विभूतेः विगसदतिशयं वस्तु सर्वं त्वमेव त्वं जीवस्त्वं प्रधानं यदिह भवदृते तन्न किञ्चित् प्रपञ्चे धर्मं वर्णाश्रमाणां श्रुतिपथविहितं त्वत्परत्वेन भक्त्या कुर्वन्तोऽन्तर्विरागे विकसति शनकैः सन्त्यजन्तो लभन्ते सत्तास्फूर्तिप्रियत्वात्मकमखिलपदार्थेषु भिन्नेष्वभिन्नं निर्मूलं विश्वमूलं परममहमिति त्वद्विबोधं विशुद्धं ज्ञानं कर्माभि भक्तिस्त्रितयमिह भवत् प्रापकं तत्र तावद् निर्विण्णानामशेषे विषय इह भवेद् ज्ञानयोगेऽधिकारः सक्तानां कर्मयोगः त्वयि विनिहितो ये तु नात्यन्तसक्ताः नाप्यत्यन्तं विरक्ताः त्वयि च धृतरसाः भक्तियोगो ह्यमीशा ज्ञानं त्वद्भक्तदाम लघुसुहृदवशात् मर्त्यलोके लभन्ते तस्मात् तत्रैव जन्म स्पृहयति भगवन् न खगो नारको वा आमिष्टं मां तु दैवाद् भवजलनिधि पोतायिति मर्त्यदेहे त्वं कृत्वा कर्णधारं गुरुम् अनुगुणवातायिदस्तारयिताः अव्यक्तं मार्गयन्तः श्रुतिभिरभिनयैः केवलज्ञानलुब्धाः क्लिश्यन्ते दीवसिद्धिं बहुतरजनुषाम् अन्ध एवाप्नुवन्ति दूरस्थः कर्मयोगोऽपि च परमफले नन्वयं भक्तियोगः त्वामूलादेव हृद्यः त्वरितमयि भवत् प्रापको वर्धतां मे ज्ञानायैवादियत्नं मुनिरपवदति ब्रह्मतत्त्वं तु शृण्वन् गाढं त्वद्पादभक्तिं शरणमयधिय तस्य मुक्तिः कराग्रे त्वद्ध्यानेऽपीह तुल्या पुनरसुकरता चित्तचाञ्चल्यहेतोः अभ्यासादाशु सख्यं तदपि वशयितुं त्वत्कृपाचारुताप्या निर्विण्णः कर्ममार्गे खलु विषमतमे त्वत्कथादौ च गाढं जातः श्रद्धोऽपि कामान् अयि भुवनपते नैव शक्नोमि हातुं तद्भूयो निश्चयेन त्वयि निहितमना दोषबुद्ध्यावजंस्तां पुष्णीयां भक्तिमेव त्वयि हृदयगते मङ्क्षुनङ्क्षन्ति शङ्काः कश्चित् क्लेशार्जितार्थ क्षयविमलमतिर्नुद्यमानो जनौघैः प्रागेव प्राह विप्रो न खलु मम जनः कालकर्मग्रहावा चेतो मे दुःखहेतुः तदिह गुणगणं भावयत् सर्वकारीत्युक्त्वा शान्तो गतस्त्वा मम च कुरु विभो तादृशीं चित्तशान्तिम् ऐलप्रागुर्वशीं प्रत्यतिविवशमनाः सेवमानच्चिरां तां गाढं निर्विद्य भूयो युवति सुखमिदं क्षुद्रमेवेति गायन्
त्वद्भक्तिं प्राप्य पूर्णः सुखतरमचरत् तद्वदुद्धूतशङ्कं भक्तो तं संक्रियामा पवनपुरपति हन्त मे रुन्दिरोगान्। गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते। दशगा 97 उत्तम भक्ति प्रार्थना मार्कण्डेय कथा वृत्तं श्रद्धरा। त्रैगुण्याभिन्नरूपं भवति हि भुवने हीनमध्योत्तमं यद् ज्ञानं श्रद्धा च कर्ता वसतिरपि सुखं कर्म चाहारभेदाः। त्वत्क्षेत्रत्वं निषेवादितु यदिह पुनः त्वत्परं तत्तु सर्वं प्राहुर्नैर्गुण्यनिष्ठं तदनु भजनतो मंक्षुसिद्धो भवेयम्। त्वय्येव न्यस्तचित्तः सुखमयि विचरन् सर्वचेष्टास्त्वदर्थं त्वद्भक्तैः सेव्यमाना न विचरितचरान् आश्रयन् पुण्यदेशान्। दस्य विप्रे मृगादिष्वपि च सममतिः मुच्यमानावमान स्पर्धासूयादिदोषः सततमखिलभूतेषु सम्पूजयेत्वा। त्वद्भावो यावदेषु स्फुरति न विशदं तावदेवं ह्युपास्तिं कुर्वन्नैकात्म्यबोधे जडिति विकसति त्वन्मयोऽहं चरेयम्। तद्धर्मस्यास्य तावद् किमपि न भगवन् प्रस्तुतस्य प्रणाशः तस्मात् सर्वात्मनैव प्रदिश मम विभो भक्तिमार्गं मनोज्ञम्। तं चैनं भक्तियोगं दृढयतु मयि मे साध्यमारोग्यमायुः दिष्ट्या तत्राभिसेव्यं तव चरणमहो भेषजा एव दुग्धम्। मार्कण्डेयो हि पूर्वं गणकनिकथित द्वादशाब्दायुरुच्चैः सेवित्वा वत्सरं त्वा तव बडनिवहैः द्रावयामास मृत्युम्। मार्कण्डेयच्छिरायुः सकल पुनरपि त्वत्परपुष्पभद्रा तीरे निन्ये तपस्यन् अतुलसुकरतिः षट्तु मन्वन्तराणि। देवेन्द्रः सप्तमस्तां सुरयुवती मरुन्मन्मथैर्मोहयिष्यन् योगोष्मप्लुष्यमाणैः न तु पुनरशगत् त्वज्जनं निर्जयेत् कः। प्रीत्या नारायणाख्यः त्वमत नरसखः प्राप्तवानस्य पार्श्वं तुष्ट्या तोष्टूयमानः स तु विविधवरैः लोभितो नानुमेने। द्रष्टुं मायां त्वदीया किल पुनरवृणोत् भक्तितृप्तान्तरात्मा माया दुःखानभिज्ञः तदपि मृगयते नूनमाश्चर्यहेतोः। याति त्वय्याशु वादाकुलजलदगलत्तोयपूर्णादिगूर्णत् सप्तार्णो राशिमग्ने जगति सतु जले सम्भ्रमन् वर्षकोटिः। दीनप्रैचिष्टदूरे वडदलशयनं कञ्चिदाश्चर्यबालं त्वामेव श्यामलाङ्गं वदनसरसिज न्यस्तपादाङ्गुलीकम्। दृष्ट्वा त्वां हृष्टरोमा त्वरितमुपगतः स्प्रष्टुकामो मुनीन्द्रः श्वासेनान्तर्निविष्टः पुनरिह सकलं दृष्टवान् विष्टपौगम्। भूयो विश्वासवातैः बहिरनुपतितो वीक्षितस्त्वत्कटाक्षैः मोदादाश्लेष्टुकामः त्वयि पिहिततनौ श्वाश्रमे प्राग्वदासीत्। गौर्या सार्धं तदग्रे पुरविदधगतः त्वत्प्रियप्रेक्षणार्ति सिद्धानेवास्य दत्त्वा स्वयमयमजरा मृत्युतादीन् गतोऽभूत्। एवं त्वत्सेवयैव स्मररिपुरपि स
प्रीयते येन तस्माद् मूर्तित्रय्यात्मकस्त्वं ननु सकलनियन्देदि सुव्यक्तमासीद् त्रांशेऽस्मिन् सत्यलोके विधिहरिपुरविद् मन्दिराणि ऊर्ध्वमूर्ध्वं तेभ्योऽप्यूर्ध्वं तु माया विकृतिविरहितो भाति वैकुण्ठलोकः तत्र त्वं कारणाम्बस्यभि पशुपकुले शुद्धसत्त्वैकरूपी सच्चिद्ब्रह्माद्वयात्मा पवनपुरपते पाहि मां सर्वरोगात् करारविन्देन पदारविन्दं मुखारविन्दे विनिवेशयन्तं वडस्य पत्रस्य पुडेशयानं बालं मुकुन्दं मनसा स्मरामि गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते। दशक 98 निष्कल ब्रह्म उपासनं वृत्तं स्रग्धर यस्मिन्नेतद्विभातं यत इदमभवद् येन छेदं एतद् योऽस्मादुत्तीर्णरूपः खलु सकलमिदं भासितं यस्य भासा यो वाचां दूरदूरे पुनरभिमनसा यस्य देवा मुनीन्द्राः नो विद्युस्त्वत्वरूपं किमु पुनरपरे कृष्ण तस्मै नमस्ते। गुरुवायूरप्पा शरणम्। जन्माथो कर्म नाम स्फुटमिह गुणदोषादिगं वानयस्मिन् लोकानामूतये यः स्वयमनुभजते तानि मायानुसारी बिभ्रच्छक्तिररूपोऽपि च बहुतर रूपोपबाध्यद्भुतात्मा तस्मै कैवल्यधाम्ने पररसपरिपूर्णाय विष्णो नमस्ते। गुरुवायूरप्पा शरणम्। नो तिर्यञ्जन्नमर्त्यं न च सुरमसुरं न स्त्रियं नो पुमांसं न द्रव्यं कर्म जाति गुणमपि सदसद्वाभिते रूपमाहुः शिष्टं यत्स्यानिषेधे सदि निगमशतैः लक्षणावृत्तितस्तद् कृच्छ्रेणावेद्यमानं परमसुखमयं भाति तस्मै नमस्ते। गुरुवायूरप्पा शरणम्। मायायां बिम्बितस्त्वं सृजसि महदहङ्कार तन्मात्रभेदैः भूतग्रामेन्द्रियादैः अपि सकलजगत् स्वप्नसङ्कल्पकल्पम् भूयः संहृत्य सर्वं कमटैव पदान्यात्मना कालशक्त्या गम्भीरे जायमाने तमसि वितिमिरो भासि तस्मै नमस्ते। गुरुवायूरप्पा शरणम्। शब्दब्रह्मेदि कर्मेत्यनुरिति भगवन् काल इत्यालबन्धि त्वामेकं विश्वहेतुं सकलमयतया सर्वथा कल्प्यमानम् वेदान्तैर्यत्तु गीतं पुरुषपर चिदात्माभिदं तत्तु तत्त्वं प्रेक्षामात्रेण मूलप्रकृतिविकृतिकृत् कृष्ण तस्मै नमस्ते। गुरुवायूरप्पा शरणम्। सत्त्वेनासत्तया वा न च खलु सदसत्त्वेन निर्वाच्यरूपा दत्तेया सावविद्या गुणफणिमधिवद् विश्वदृश्यावभासम् विद्यात्वं सैव याता श्रुतिवचनलवैः यत्कृपास्यन्दलाभे संसारारण्यसद्यः तृडन परशुतामेति तस्मै नमस्ते। गुरुवायूरप्पा शरणम्। भूषासु स्वर्णवद्वा जगति गडशरावादिगे मृत्तिकावद् तत्त्वे सञ्चिन्त्यमाने स्फुरति तदधुनाभि अद्वितीयं वपुस्ते स्वप्नद्रष्टुप्रबोधे
तिमिरलयविदौ जीर्णरज्जोश्च यद्वद् विद्यालाभे तथैव स्फुटमपि विकसेत् कृष्ण तस्मै नमस्ते गुरुवायूरप्पा शरणम् यद्भीत्योदेति सूर्यो दहति च दहनो वाति वायुस्तदान्ये यद्भीता पद्मजाद्याः पुनरुचितबली आहरन्तेऽनुकालम् येनैवारोपिता प्राक् निजपदमपि ते च्छाविदारश्च पश्चात् तस्मै विश्वं नियन्त्रे वयमपि भवते कृष्ण कुर्मः प्रणामम् गुरुवायूरप्पा शरणम् त्रैलोक्यं भावयन्तं त्रिगुणमयमिदं त्र्यक्षरस्यैकवाच्यं त्रीशानामैक्यरूपं त्रिभिरभिनिगमैः धीयमानस्वरूपम् तिस्रोऽवस्थाविदन्तं त्रियुगजनिजुषं त्रिक्रमाक्रान्तविश्वं त्रैकाल्ये भेदहीनं त्रिभिरहमनिशं योगभेदैर्भजेत्वा गुरुवायूरप्पा शरणम् सत्यं शुद्धं विबुद्धं जयति तव वपुः नित्यमुक्तं निरीहं निर्द्वन्द्वं निर्विकारं निखिलगुणगण व्यञ्जनाधारभूतम् निर्मूलं निर्मलं तन्निरवधिमहिमूलासि निर्लीनवन्तः निस्सङ्कानामुनीना निरुपमपरमानन्दसान्द्रप्रकाशम् गुरुवायूरप्पा शरणम् दुर्वारं द्वादशारं त्रिशतपरिमिलत् षष्टिपर्वाभिवीतं सम्भ्राम्यक्रूरवेगं क्षणमनुजगदाच्छिद्य सन्तावमानं चक्रं ते कालरूपं व्यतयतु न तु मां त्वत्पदैकावलम्बं विष्णो कारुण्यसिन्धो पवनपुरपते पाहि सर्वामयौगा गुरुवायूरप्पा शरणम् यत्तु त्रैलोक्यरूपं दददपि च ततो निर्गतोऽनन्तशुद्ध ज्ञानात्मा वर्तसे त्वं तव खलु महिमा शोभितावान् किमन्यत् स्तोगस्ते भाग एवाखिलभुवनतया दृश्यते त्र्यंशकल्पम् भूयिष्ठं सान्द्रमोदात्मकमुपरि ततो भाति तस्मै नमस्ते गुरुवायूरप्पा शरणम् अव्यक्तं ते स्वरूपं दुरधिगमतमं तत्तु शुद्धैकसत्त्वं व्यक्तं चाप्येतदेव स्फुटममृतरसाम्भोधिकल्लोलतुल्यं सर्वोत्कृष्टामभीष्टां तदिकगुणरसे नैव चित्तं हरन्ति मूर्तिं ते संश्रयेऽहं पवनपुरपते पाहि मां कृष्ण रोगा गुरुवायूरप्पा शरणम् गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिल गुरो भगवन् नमस्ते दशका 99 वेदमन्त्र विष्णुस्तुति वृत्तं श्रद्धर विष्णोर्वीर्याणि को वा कथयतु धरणीः कश्चरीणोन्मिमीते यस्यैवाङ्घ्रित्रयेण त्रिजगदभिमितं मोदते पूर्णसम्पत् योऽसौ विश्वानि दत्ति प्रियमिह परमं धाम तस्याभियाय त्वद्भक्ता यत्र माद्यन्ति अमृतरसमनन्दस्य यत्र प्रवाहः आद्यायाशेषकर्त्री प्रतिनिमिषनवीनाय भद्रे विभूदेः भक्तात्मा विष्णवीयः प्रदिशति हविरादीनि यज्ञार्चनादौ कृष्णाद्यं जन्मयो वा महदिगमहतो वर्णयेत् सोऽयमेव प्रीतपूर्णो यशोभिः त्वरितमभिसरेत् प्राप्य मन्दे पदं ते
हे स्तोतारः कवीन्द्राः तमिह खलु यथा चेतयद्वे तथैव व्यक्तं वेदस्य सारं प्रणुबद जननोपातलीला कथाभिः जानन्तच्चास्य नामान्यखिलसुखकराणीति सङ्कीर्तयध्वं हे विष्णो कीर्तनाद्यैः तव खलु महतः तत्त्वबोधं भजेयम् विष्णो कर्माणि सम्पश्यद मनसि सदा यैष धर्मानबध्नाद् यानीन्द्रस्यैष भृत्यः प्रियसख इव च व्यातनोक्षेमकारी वीक्षन्ते योगसिद्धाः परपदमनिशं यस्य सम्यक् प्रकाशं विप्रेन्दा जागरूकाः कृतबहुनुतयो यच्च निर्भासयन्ते नो जातो जायमानोऽपि च समधिगत स्त्वन्महिम्नोऽवसानं देव श्रेयांसि विद्वान् प्रतिमुहुरपि ते नाम शंसामि विष्णो तं त्वां संस्तौमि नानाविधनुतिवचनैः अस्य लोकत्रयस्यापि ऊर्ध्वं विप्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके आपसृष्ट्यादिजन्याः प्रथममयि विभो गर्भदेशे ददुस्त्वां यत्र त्वय्येव जीवाः जलशयन हरि सङ्कता ऐक्यमापन् तस्याजस्य प्रभोते विनिहितमभवत् पद्ममेघं हि नाभौ दिक्पत्रं यत्किलाहुः कनकधरणिभृत् कर्णिकां लोकरूपं हे लोका विष्णुरेतद् भुवनमजनयत् तन्न जानीत यूयं युष्माकं ह्यन्तरस्थं किमपि तदपरं विद्यते विष्णुरूपं नीहारप्रख्यमाया परिवृतमनसो मोहिता नामरूपैः प्राणप्रीत्येकतृप्ताः चरतमकपराः हन्तनेच्छा मुकुन्दे मूर्ध्नामश्नां पदाना वहसि खलु सहस्राणि सम्पूर्य विश्वं तत्प्रोत्क्रम्याभितिष्ठन् परिमितविवरे भासि चित्तान्तरेऽपि भूतं भव्यं च सर्वं परपुरुषः भवान् किञ्च देहेन्द्रियादिषु आविष्टोऽप्युद्गतत्वात् अमृतसुखरसं चानुभुङ्क्षे त्वमेव यत्तु त्रैलोक्यरूपं दददपि च ततो निर्गतोऽनन्तशुद्धज्ञानात्मा वर्तसे त्वं तव खलु महिमा सोऽपितावान् किमन्यत् स्तोगस्ते भाग एवाखिलभुवनतया दृश्यते त्र्यंशकल्पं भूयिष्ठं सान्द्रमोदात्मकमुपरि ततो भाति तस्मै नमस्ते अव्यक्तं ते स्वरूपं दुरधिगमतमं तत्तु शुद्धैकसत्त्वं व्यक्तं चाप्येतदेव स्फुटममृतरसाम्बोधिकल्लोलतुल्यं सर्वोत्कृष्टामभीष्टां तदिह गुणरसे नैव चित्तं हरन्ति मूर्तिं ते संश्रयेऽहं पवनपुरपते पाहि मां कृष्ण रोगात् गुरुवायूरप्प शरणं गोपिका जीवनस्मरणं गोविन्द गोविन्द नारायण अखिलगुरो भगवन्नमस्ते दशका 100 भगवान् केशादिपादवर्णनं वृत्तं स्रक्तरा अग्रे पश्यामि तेजो निबिडतरकलायावलीलोभनीयं पीयूषाप्लावितोऽहं तदनु तदुदरे दिव्यकैशोर्यवेषं तारुण्यारम्भरम्यं परमसुखरसास्वादरोमाञ्चिताङ्गैः आवीतं नारदाद्यैः विलसदुपनिषत्
सुन्दरीमण्डलैश्च नीलाभं कुञ्चिदाग्रं खनममलतरं संयतं चारुभङ्ग्या रत्नोत्तं साविरामं वलयिदमुदयच्चन्द्रगैपिञ्चजालैः मन्दारस्रंनिमीतं तव पृथुकबरीभारमालोकयेऽहं स्निग्धस्वेदोद्वपुण्ड्रा अपि च सुललितां फालबालेन्दुवीती हृद्यं पूर्णानुकम्पार्णवमृदुलहरी चञ्चलभ्रूविलासैः आनीलस्निग्धपक्ष्मावलिपरिलसितं नेत्रयुग्मं विभोते सान्द्रच्छायं विशालारुणकमलदलाकारम् आमुक्ततारं कारुण्यालोकलीला शिशिरितभुवनं क्षिप्यतां मय्यनाथे उत्तुङ्गोलासिनासं हरिमणिमुकुर प्रोल्लसद्गण्डपालि व्यालोलत्कर्णपाशाञ्चितमकरमणि कुण्डलद्वन्द्वदीप्रम् उन्मीलद्दन्तपङ्क्ति स्फुरदरुणधरच्छाय बिम्बादरान्तः प्रीतिप्रस्यन्ति मन्दस्मितमधुरतरं वक्त्रमुद्भासतां मे बाहुद्वन्द्वेन रत्नोज्ज्वलवलयभृता शोणपाणिप्रवाळेनोपातामेणुनाळि प्रसृतनगमयूखाङ्कुली सङ्कषारा कृत्वा वक्त्रारविन्दे सुमधुरविकसत् रागमुद्भाव्यमानैः शब्दब्रह्मामृतैस्त्वं शिशिरितभुवनैः सिञ्च मे कर्णवीति उत्सर्पत्कौस्तुभश्री तदिभिररुणितं कोमलं खण्डदेशं वक्षश्रीवत्सरम्यं तरलतरसमुद्दीप्रहारप्रतानं नानावर्णप्रसूनावलिकिसलैनी वन्यमालां विलोल लोलम्बां लम्बमाना उरसि तव तथा भावये रत्नमाला अङ्गे पञ्चाङ्करागैः अतिशयविकसत् सौरभाकृष्टलोकं लीनानेकत्रिलोकी विततिमभिकृशां बिभ्रदं मध्यवल्ली शक्रास्मन्यस्त तप्तोज्ज्वलकनकनिभं पीतचेलं ददानं ध्यायामोदीप्ररश्मि स्फुटमणिरशना किङ्किणीमण्डितं त्वा ऊरू चारु तवोरू घनमसृणरुचौ चित्तचोरौ रमायाः विश्वक्षोभं विशङ्क्य ध्रुवमनिशमुभौ पीतचेलावृताङ्कौ आनम्राणां पुरस्तात् न्यसनधृतसमस्तार्तपाली समुद्गच्छायं जानद्वयं च क्रमपृतुलमनोज्ञे च जङ्गे निषेवे मञ्जीरं मञ्जुनादैरिव पदभजनं श्रेय इत्यालपन्तं पादाग्रं भ्रान्तिमज्जद् प्रणतजनमनो मन्दरोद्धारकूर्मम् उत्तुङ्गाताम्रराजन्नकरहिमकरज्योत्स्नया चाश्रिताना सन्दाबध्वान्तहन्त्री ततिमनुकलये मङ्गलाम् अङ्गुलीना योगीन्द्राणां त्वदङ्गेष्वधिकसुमधुरं मुक्तिभाजां निवासो भक्तानां कामवर्ष द्युतरुकिसलयं नाथ ते पादमूलम् नित्यं चित्तस्थितं मे पवनपुरपते कृष्ण कारुण्यसिन्धो कृत्वा निःशेषतापान्
प्रदिशतु परमानन्दसन्तोहलक्ष्मी आज्ञात्वा ते महत्त्वं यदिह निगदितं विश्वनाथ क्षमेताः स्तोत्रं चैतत्सहस्रोत्तरमधिकतरं त्वत्प्रसादाय भूयात् द्वेधा नारायणीयं श्रुतिषु च जनुषा स्तुत्यता वर्णनेन स्फीतं लीलावतारैः इदमिह कुरुताम् आयुरारोग्यसौख्यम् सान्द्रानन्दावबोधात्मकम् अनुपमितं कालदेशावधिभ्या निर्मुक्तं नित्यमुक्तं निगमशतसहस्रेण निर्भास्यमानम् अस्पष्टं दृष्टमात्रे पुनरुपुरुषार्थात्मकं ब्रह्मतत्त्वं तत्तावद्भाति साक्षात् गुरुपवनपुरे हन्त भाग्यं जनानाम् പൊന്നു ഗുരുവായൂരപ്പനേ ശരണം ആനന്ദചിന്മയനേ ശരണം ചോറ്റാനിക്കര ഭഗവതി അമ്മയേ ശരണം നാരായണ അഖില ഗുരോ ഭഗവൻ നമസ്തേ സർവത്ര ഗോവിന്ദനാമ സങ്കീർത്തനം ഗോവിന്ദ ഗോവിന്ദ